कविताकुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिता घोराशि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षां मम सेवकस्य भगवन् विश्वेशभीते कुतः। विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्यानरतिप्रदक्षिण सपर्यालोकनाकर्णने जिह्वा चित्तशिरो गृहस्थनयन श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मामेव जः गाम्भीर्यं परिखापदं घनधृतिः प्राकारमुक्त्यगुणस्तोमश्चाप्तबलं धनेन्द्रियजयो वाराणि देहे स्थितः विद्यावस्तुसमृद्धिरित्यखिलसामग्री समेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु मा गच्छत्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिकिरात मामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचितानाभं च सम्प्राप्स्यसि करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डलोस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः मुहरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दश्शाखिशिखान्विते द्विजवरैः संसेविते शाश्वते सौख्यापादिनि क्षीरभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यजवृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु आचरणे नखराजिकान्तिविभवैः उद्यत्सुधा वैभवैः आदौ देति च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनि हृदारामेघजीर्णच्छदाः स्रस्ता भक्तिलतार्चटाविलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणपूरका च भवजः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत्सद्वासनाविष्कृतम् शम्भुध्यानसरोवरं व्रजमनोहं सावतं सस्थिरं किं क्षुद्राश्रयबल्बलभ्रमण सञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता
वेद्यभक्तिलतिका शाखोपशाखान्विता चेर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगीन्द्राभरणं समस्त